रोत्सावाक्यतरद्दुष्मियं जिष्टभोजां सुमिताम् अग्रवीरम् इन्द्रस्वामेन पञ्चसेन मध्यमितर्मादेन सकरेण रक्ष्या विद्यार्थनिमार्थं रक्षार्थं दीक्षाकङ्कण धारणमहर्तस्महर्तास्तु वेदसमूर्तकाले तुर्यादीनं नवानां ग्रहाण ये ये ग्रहाः अत्यन्तानुकूल्यतावलसिद्धिरस्तु तदास्तु कुడి చేతులు మార్చుకోండి भूस्रावाक्यन्तरुद्दुष्मियं जुष्टभुजां सुमिताम् अग्रवीरम् इन्द्रस्वामेन पञ्चदशेन मध्यमितर्मासेन सकरेण रक्ष्या दीक्षार्थनियमार्थं रक्षार्थं दीक्षाकङ्कण धारणमहर्तसमहर्तास्तु वेदसमूर्तकाले तुर्यादीनं नवानां ग्रहाणां ये ये ग्रहाः अत्यन्तानुकूल्यतावलसिद्धिरस्तु तदास्तु ఒకటే ప్రేమ రెండు ప్రేమలే కదా ఒకటే ప్రేమ అంటే అది రే